श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकादशः सर्गः। सबभूव कृशो राजा मैथिली काममोहितः, असन्माना च सुहृदां पापः पापेन कर्मणा। अतीव कामसम्पन्नो वैदेही मनुचिन्तयन्, अतीतसमये काले तस्मिन् वै युधि रावणः। अमात्यैश्च सुहृद्भिश्च प्राप्तकालम् मन्यत, हेमजालवितमं विततं मणिविद्रुमभूषितम्। उपगम्य विनीताश्वम् आरुरोह महारथम्, तमास्थाय रथश्रेष्ठं महामेघसमस्वनम्। प्रययो रक्षसां श्रेष्ठो दशग्रीवसभां प्रति, असिच्छर्मधरा योधा सर्वायुधधरास्ततः। राक्षसा राक्षसेन्द्रस्य प्रस्थात् सम्प्रतस्थिरे, नानाविकृतवेषाश्च नानाभूषणभूषिताः। पार्श्वतः पृष्ठतश्चैनं परिवार्य युयुस्तदाम्। रथैश्चातिरथाः शीघ्रं मत्तैश्च वरवारणैः। अनुपेतुर्दशग्रीवम् आक्रीडद्भिश्च वाजिभिः, नादापरिगसस्ताश्च शक्तितोमरपाणयः। परश्वधराश्चान्ये तथान्ये शूलपाणयः, ततस्तूर्यसहस्राणां संजज्ञे निःस्वनो महान्। तुमुलशङ्कश दश सभां गच्छति रावणे, सनेमि घोषेण महान्। सहसाभिनिनादयन् राजमार्गं श्रिया जुष्टं प्रतिपेदे महारथः। विमलं चापपत्रं च प्रगृहीतमशोभत, पाण्डुरं राक्षसेन्द्रस्य पूर्णस्ताराधिपो यथा। हेममञ्जरिगर्भे च शुद्धस्फटिकविग्रहे चामरव्यजने तस्य रेजतु सव्यदक्षिणे। ते कृताञ्जलयः सर्वे स्थस्थं रथस्थं पृथिवीस्थिताः, राक्षसा राक्षसश्रेष्ठं शिरोभिस्तं ववन्दिरे, राक्षसै स्तूयमानस्सज्जा शीर्भिररिदमः अरिन्दमः। राक्षसै स्तूयमानसं संजयाशीर्भिरन् अरिन्दमः। आससादमहातेजा सभां विरचितां तदा, सुवर्णरजतास्तीर्णां विशुद्धस्फटिकान्तराम्। विराजमानो वपुषा रुक्मपट्टोतरच्छदां, तां पिशा चषतैः षग्भिर् अभिगुप्तां सदा प्रभाम्। प्रविवेश महातेजा सुकृतां विश्वकर्मणा, तस्या स वैदूर्यमयं प्रियकाजिन संवृतं। महत्सोपाश्रयं भेजे रावणः परमासनं, ततशशास्तेश्वर दूतान् लघुपराक्रमान्। समानयत मे क्षिप्रम् इहैतान् राक्षसानिति, कृत्यमस्ति महज्जाने कर्तव्यमिति शत्रुभिः। राक्षसास्तद्वच श्रुत्वा लङ्कायां परिचक्रमुः, अनुगेहमवस्थाय विहारशयनेषु च उद्यानेषु च रक्षांसि चोदयन्तो ह्यभीतवत्। तेरतान्तचरा एके दृप्तानेके दृढान् हयान्, नागानेके
अतिरुरुहुर्जग्मुश्चक्रे चैक्रे पदाधयः सापुरी परमाकीर्णा रथकुञ्जरवाजिभिः सम्पतद्भिर्विरुचे गरुर्मद्भिरिवाम्बरं ते वाहनान्यवस्थाय यानानि विविधानि च सभां पद्भिर्प्रविविशुः सिंहागिरिगुहामिव राज्ञः पादौ गृहीत्वा तु राज्ञा ते प्रतिपूजिताः पीठेष्वन्ये बृसीष्वन्ये बृसीष्वन्ये भूमौ केचिदुपाविशन् ते समेत्य सभायां वै राक्षसराजशासनात् यथार्हम् उपतुस्ते रावणं राक्षसाधिपं मन्त्रिणश्च यथा मुख्या निश्चिता तेषु पण्डिताः अमात्याश्च गुणोपेताः सर्वज्ञा बुद्धिदर्शनः दर्शनाः समित्युत्सर शतशः शूराश्च बहवस्तदा सभायां हेमवर्णायां सर्वार्थस्य सुखाय वै रम्यायां राक्षसेन्द्रस्य समेयुस्तत्र सङ्गशः ततो महात्मा विपुलं सुयुग्यं रथं वरं हेम विचित्रिताङ्गं शुभं सभास्थाय ययौ यशस्वी विभीषण संसदमग्रजस्य सपूर्वजाया वरज शशंस नामात पञ्चश्चरणौ ववन्दे शुक्रः प्रहस्तश्च ततैव तेभ्यो ददौ यथार्हं पृथगासनानि सुवर्णानामनि भूषणानां सुवाससां संसादिराक्षसानां तेषां परार्ध्या गुरुचन्दनानां स्रजां च गन्धाः प्रवभु समन्तान् न चक्षुर्नानृतामाह कश्चित् सभासदो नापि जजल्पुरुच्छैः संसिद्धार्था सर्व एवोग्रवीर्या भर्तुः सर्वे ददृशाननं ते स रावणशास्त्रभृतां मनस्विनां महाबलानां समितौ मनस्वी तस्यां सभायां प्रभया चकाशे मध्ये वसूनामिव वज्रहस्तः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकादशः सर्गः।